येषां प्राणिनां समवर्तिने कालाय कालरूपाय पितॄणां पतये नमः। निरुदिग्भागे निरुदमावाहयामि। ओम मोषु नः परा अपरा निरुदिर्दुर्हणावधेतु पतीष्टतृष्णया सह। समस्तगीर्वाणा गर्वनिर्वापकारिणे अशेषासुरनाथाय रक्षोधिपतये नमः। वारुण दिग्भागे बं बं वरुणाय सर्वजलाधिपतये नमः इति वरुणमावाहयामि। ओम इमं मे वरुणश्रुतिहमद्याज मृडया त्वामवस्सुराजगे। पश्चिम राष्ट्राधिपतये पाशबाणये रक्तांबराय पीयूषधवलाकारमूर्तये। वाजिं दिग्भागे ओम यं वाजवे जगत्प्राणाधिपतये नमः इति वायुमावाहयामि। ओम तव वाजवृतस्पते त्वष्टुर्जामातरद्भुता आभांस्यावृणीमहे। समस्तभूतानां प्राणभूताय वायवे सदा गमनशीलाय पालकप्रियबान्धवे। उत्तर दिग्भागे ओम तं कुबेराय सर्वधनाधिपतये नमः इति कुबेरमावाहयामि। ओम सोमोऽधेनपुं सोमो अर्वन्दभाषुं सोमो वीरं कर्मण्यं ददातु साधन्यं विरक्षकं सभेयं विदुश्रवणं यो ददाशदस्मै। कुबेरो जयतु श्रीमान् अलकानगरेश्वरः शङ्करस्य प्रियसखो यक्षाणां पतये नमः। ओम शं ईशानाय पशुपतये नमः ईशान्य दिग्भागे ईशानमावाहयामि। ओम तमीशानं जगतस्तस्थुषस्पतिं धियं जिन्वपवसे होमहे वयं पूषा नो यथा वेदसामसद्वृधे रक्षिता पाजरदब्धस्वस्तये। भूतानां सर्वं संहारमूर्तये भुजङ्गराय भूषाय भूतानां पतये नमः। इत्यष्टदिक्पालकानावाहयामि। तदनन्तरं किरीटादिपादुकान्तम् आवाहयामि। तृतीयमण्डलमध्ये राजमकुटं संस्थाप्य तस्मिन् सम्राट्शक्तिमावाहयामि। ओम सम्राज्ञे नमः श्रीमन्नारायणमावाक्य। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। पूर्वदिग्भागे पादुकाद्वयं संस्थाप्य तस्मिन् आदिशेषमावाहयामि। ओम आदिशेषाय विद्महे विष्णुदत्ताय धीमहि तन्नः शेषः प्रचोदयात्। मण्डलस्य आग्नेयदिग्भागे राजदण्डं संस्थाप्य तस्मिन् श्री विश्वक्सेनमावाहयामि। ओम विश्वक्सेनाय नमः इति विश्वक्सेनमावाक्य। ओम विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। मण्डलस्य दक्षिणदिग्भागे राजमुद्रिकां संस्थाप्य तस्मिन् श्री महालक्ष्मीमावाहयामि। ओम श्रीं श्रियै नमः इति महालक्ष्मीमावाक्य। ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। मण्डलस्य नैऋदिग्भागे हारद्वयं संस्थाप्य तस्मिन् भूदेवीं नीलादेवीं च आवाहयामि। ओम भूं भूम्यै नमः ओम नीं नीलायै नमः इति भूनीलादेव्यौ च आवाह्य। ओम धनुर्धरायै विद्महे सर्वसिद्धिं च धीमहि तन्नो धरा प्रचोदयात्। महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीला प्रचोदयात्। मण्डलस्य पश्चिमदिग्भागे चामरद्वयं संस्थाप्य तस्मिन् श्री वैनतेयमावाहयामि। ओम गरुडाय नमः इति गरुडमावाह्य। ओम तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। मण्डलस्य वायव्यदिग्भागे श्वेतच्छत्रं संस्थाप्य तस्मिन् अनन्तमावाहयामि। ओम अनन्ताय नमः इति अनन्तमावाह्य। तस्महे नागराजाय धीमहि तन्नः शेषः प्रचोदयात्। मण्डलस्य उत्तरदिग्भागे राजखड्गं संस्थाप्य तस्मिन् श्री सुदर्शनमावाहयामि। ओम श्री सुदर्शनाय नमः इति सुदर्शनमावाह्य। चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नः चक्रः प्रचोदयात्। मण्डलस्य ईशान्यदिग्भागे मुक्ताहाराणि संस्थाप्य तस्मिन् चन्द्रमावाहयामि। ओम चन्द्राय नमः इति चन्द्रमावाह्य। ओम चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। सर्वेभ्यो नमः देवताभ्यो नमः
సకలోపచార పూజాన్ నమస్కారాన్ సమర్పయామి. ఈ మండలంలో ముందుగా ఆ వైపు కలశాలకు కుడివైపు ఉండేటువంటి మండలంలో బ్రహ్మ విష్ణు మహేశ్వరుల్ని బ్రహ్మ సరస్వతి